प्रथमभागः अथ त्रयोदशोऽध्यायः 13th chapter रागं करहरप्रिया श्री सद्गुरुरुवाच सर्वभूतेषु संव्याप्तं वासुदेवं सनातनं यः पश्येत् प्रेमभावेन स हि भागवतोत्तमः रागद्वेषविहीनानां वासुदेवात्मनां सदा अद्वैतपरमानन्दः सर्वत्र ननु लभ्यते अशुद्धहृदया लोके मोहिता विष्णुमायया भेदभावेन पश्यन्ति सर्वभूतानि मानवाः वेदस्तु व्यवहाराय सर्वभूतेषु कल्पितः किन्तु कृष्णात्मकं सर्वं वीक्षन्ते तत्त्वदर्शिनः शहाजिराजनगरे कश्चित् आसीत् महामनाः वेङ्कटेश इति ख्यातः महाभागवतोत्तमः ज्ञानवैराग्यसम्पूर्णः सर्वशास्त्रविशारदः दयावान् सर्वजीवेषु प्रसन्नहृदयो महान् वैदिकाचारसंयुक्तः भगवन्नाम तत्परः शान्त्यादिगुणसम्पन्नः दोषदर्शनवर्जितः स एकदा पितृश्राद्धे विप्राराधनतत्परः श्रातुं कवेरजायां तु प्रतस्थे चिन्तयन् हरिं मार्गे मध्ये तु चण्डालं क्षुत्क्लान्तजठरं तदा भूतले पतितं दीनं ददर्श च यदृच्छया कण्ठस्थप्राणकस्सोऽपि जरटः पीडितक्षुधा ययाचे वेङ्कटेशार्यम् अन्नं देहीति दुःखितः तं दृष्ट्वा वेङ्कटेशार्यः करुणापूर्णमानसः वासुदेवं स्मरन् तस्मै श्राद्धानं प्रददौपत गृहसम्मार्जनं कृत्वा पुनः पुण्याहवाचनं ब्राह्मणानाह्वयामास विनीतो भोजनाय सः किन्तु ते ब्राह्मणा क्रुद्धा निन्दन्तो बहुधा तदा अवोचन् वेङ्कटेशार्यं सर्वशास्त्रविशारदं ब्राह्मणा ऊचुः ब्राह्मणा अधममूकस्त्वं नूनं पण्डितमान्यसे वर्णाश्रमकुलाचारम् अतिक्रम्य प्रवर्तसे यस्त्वं श्राद्धानमादाय चण्डालाय ददासि च सत्वं चण्डालतां प्राप्तो दूरं गच्छ सुदुर्मते श्रीवेङ्कटेशार्य उवाच वासुदेवात्मकं सर्वं भेदो नैव हि विद्यते तस्मादेवं कृतं विप्राः तस्मान् मां क्षन्तुमर्हत ब्राह्मणा ऊचुः एवम् आन्वीक्षि किं विद्यां प्रलपन् आत्मवानिव समयाचारमुल्लङ्घ्य त्वया पापं कृतं महत् प्रायश्चित्तं विधास्यामः पापवृत्तस्य ते द्विजय स्नात्वा भागीरथी तीर्थे सद्यः पूतो भविष्यसि श्रीवेङ्कटेशार्य उवाच आपद्धर्मं तु विज्ञाय मृतप्रायं विलोक्यतं श्राद्धानम् अपि दत्तं तत्
पापम् अत्र न विद्यते तथापि एवं करिष्यामि प्रायश्चित्तं द्विजोत्तमा किन्तु वार्धक्यदीनोऽहम् यात्रायै शक्नुयां कथम् तस्मात् अस्मिन् मम गृहे कूपे गङ्गां सुनिर्मलाम् आनयामि द्विजश्रेष्ठाय युष्माकं सन्निधाविह श्रीसद्गुरुर्वाच इत्युक्त्वा वैष्णवश्रेष्ठः वेङ्कटेशो दृढव्रतः गत्वा कूपसमीपं च प्रार्थयामास जानवी यद्यस्ति वासुदेवो हि सर्वजीवेषु अभेदतः ममापि यदि तद्भक्तिः अत्र आविर्भव जाह्नवी इति सम्प्रार्थिता देवी जाह्नवी लोकपावनी आविर्बभूव सहसा तस्मात् कूपाद् विशेषतः विष्णुपादाब्जसम्भूतां शिवचूडा विभूषणां गङ्गां प्रणम्य सन्तुष्टः बभूव ब्रह्मवित्तमः एतद् अद्भुतमालोक्य सर्वेऽपि ब्राह्मणाः तदा प्रणम्य वेङ्कटेशार्यं भीतभीताः तमब्रुवन् ब्राह्मणा ऊचुः भगवन्न एव जानीमः तव वैभवम् ईदृशं तस्मादेव किलास्माभिः बहुधा निन्दितो भवान् साक्षात् महादेवः वासुदेवः अपि वा भुवि अवतीर्णोऽस्ति कृपया समुद्धर्तुम् इमं जनम् श्रीवेङ्कटेशार्य उवाच न मे किमपि माहात्म्यं जानीत ब्राह्मणोत्तमाः एतद्धि परमेशस्य नाम कीर्तन वैभवम् सदा सर्वत्र कृष्णस्य कुरुध्वं नाम कीर्तनं शम्भो शङ्कर गोविन्दाय माधव इति द्विजोत्तमाय शम्भो शङ्कर गोविन्द गोविन्दाय माधवाय शम्भो शङ्कर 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 गोविन्द माधव इति द्विजोत्तमाय एवं संकीर्तितो विष्णुः वेदवेद्यो जनार्दनः करोति सफलं नूनं स्वधर्म आचरणं च वः श्रीसद्गुरुरुवाच इत्युक्त्वा वेङ्कटेशार्यः सान्त्वया स वैदिकान् तेऽपि सत्सङ्गमाहात्म्यात् चक्रुः संकीर्तनं हरे इति श्रीकृष्णप्रेमि महाप्रभु विरचिताय श्रीवैष्णव संहितायां प्रथमभागे श्रीधर वेङ्कटेशार्य चरितं नाम त्रयोदशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनाम संकीर्तनं
గోవింద గోవింద. ప్రేమికేంద్ర సద్గురునాథ మహారాజ్ కి జై.